ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీ గురుభ్యో నమః. అఖండమండలాకారం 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 వ్యాప్తం యేన చరాచరం వ్యాప్తం యేన చరాచరం వ్యాప్తం యేన చరాచరం తత్పదం దర్శితం యేన తత్పదం దర్శితం యేన తత్పదం దర్శితం యేన తస్మై శ్రీ గురవే నమః. తస్మై శ్రీ గురవే నమః. తస్మై శ్రీ గురవే నమః. అఖండమండలాకారం వ్యాప్తం యేన చరాచరం తత్పదం దర్శితం యేన తస్మై శ్రీ గురవే నమః. అజ్ఞానతిమిరాంధస్య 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 జ్ఞానాంజనశలాకయా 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 చక్షురున్మీలితం యేన చక్షురున్మీలితం యేన చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. తస్మై శ్రీ గురవే నమః. తస్మై శ్రీ గురవే నమః. అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్దేవో మహేశ్వరః గురుర్దేవో మహేశ్వరః గురుర్దేవో మహేశ్వరః గురుః సాక్షాత్ పరం బ్రహ్మ గురు సాక్షాత్ పరం బ్రహ్మ గురు సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. తస్మై శ్రీ గురవే నమః. తస్మై శ్రీ గురవే నమః. గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్దేవో మహేశ్వరః గురు సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. స్థావరం జంగమం వ్యాప్తం స్థావరం జంగమం వ్యాప్తం స్థావరం జంగమం వ్యాప్తం యత్కించిత్ సచరాచరం యత్కించిత్ సచరాచరం యత్కించిత్ సచరాచరం తత్పదం దర్శితం యేన తత్పదం దర్శితం యేన తత్పదం దర్శితం యేన తస్మై శ్రీ గురవే నమః. తస్మై శ్రీ గురవే నమః. తస్మై శ్రీ గురవే నమః.
स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं चिन्मयं व्यापि यत्सर्वं चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं त्रैलोक्यं सचराचरं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तत्पदं दर्शितं येन तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न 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 विराजितपदाम्बुजः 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 वेदान्ताम्बुजसूर्यो यः वेदान्तभुजसूर्यो यः वेदान्तम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यशाश्वतशान्तः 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 व्योमातीतो निरञ्जनः व्योमातीतो निरञ्जनः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः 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 तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। चैतन्यशाश्वतशान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः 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 तत्त्वमाला विभूषितः तत्त्वमाला विभूषितः तत्त्वमाला विभूषितः मुक्तिमुक्तिप्रदाता च भुक्तिमुक्तिप्रदाता च भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः
तत्त्वमाला विभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्म सम्प्राप्त अनेकजन्म सम्प्राप्त कर्मबन्धविदाहिने कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्री गुरवे नमः। तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। अनेकजन्म सम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोर्पादोदकं सम्यक् गुरोः पादोदकं सम्यक् तस्मै श्री गुरवे नमः। तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोर्पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तत्त्वं न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः न गुरोरधिकं तपः न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तत्त्वज्ञानात् परं नास्ति तत्त्वज्ञानात् परं नास्ति तस्मै श्री गुरवे नमः। तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथ श्रीजगन्नाथः मन्नाथ श्रीजगन्नाथः मन्नाथ श्रीजगन्नाथः मद्गुरु श्रीजगद्गुरुः मद्गुरु श्रीजगद्गुरुः मद्गुरु श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा मदात्मा सर्वभूतात्मा मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। मन्नाथ श्रीजगन्नाथः मद्गुरु श्रीजगद्गुरुः
मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। गुरुरादिरनादिश्च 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 गुरु परमदैवतम् गुरुः परमदैवतं गुरुः परमदैवतं गुरोर्परतरं नास्ति गुरोः परतरं नास्ति गुरोः परतरं नास्ति तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्री गुरवे नमः। त्वमेव माता च पिता त्वमेव त्वमेव माता च पिता त्वमेव त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव त्वमेव सर्वं मम देवदेव त्वमेव सर्वं मम देवदेव त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव ब्रह्मानन्दं परमसुखदं ब्रह्मानन्दं परमसुखदं ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं केवलं ज्ञानमूर्तिं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं द्वन्द्वातीतं गगनसदृशं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् तत्त्वमस्यादिलक्ष्यं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलम् एकं नित्यं विमलमचलम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतम् सर्वदी साक्षिभूतं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं भावातीतं त्रिगुणरहितं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि सद्गुरुं तं नमामि सद्गुरुं तं नमामि ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं
सद्गुरुं तं नमामि।